श्री दुर्गा परमेश्वरी स्तोत्रम्। एतावन्तं समयं सर्वापद्भ्योऽपि रक्षणं कृत्वा देशस्य परमिदानीं ताटस्थ्यं केन वहसि दुर्गाम्बा। अपराधा बहुशः खलु पुत्राणां प्रतिपदं भवन्त्येव। को वा सहते लोके सर्वांस्तान्मातरं विहायैकाम्। मा भज दुर्गे ताटस्थ्यं पुत्रकेषु दीनेषु। के वा गृह्णन्ति सुतान् मात्रा त्यक्तान् वदाम्बिके लोके। इतः परं वा जगदम्ब जातु देशस्य रोग प्रमुखापदोऽस्य। नास्युस्तथा कुर्वचलां कृपाम् इत्यभ्यर्थनां मे सफलीकुरुष्व। पापहीना जनतावन दक्षाः सन्ति निर्जरवरान कियन्तः। पापपूर्ण जनरक्षण दक्षां त्वां विना भुवि परां न विलोके। इति शृङ्गेरी जगद्गुरु विरचितं श्री दुर्गा परमेश्वरी स्तोत्रम्।